वदना वदनाम्बुजे सर्वदा सर्वदा स्माकं सन्निधिं प्रिय परमादरणीयाः पूज्याः गुरवः सर्वे विद्वांसः प्रियाः छात्राः प्रथमं तु क्षमां याचे मया आङ्ग्लवत् वेशधारणं कृतं वर्तते मया मनसापि न चिन्तितमासीत् निश्चितमासीत् यत् मया एतादृशं तत्र किमपि वक्तव्यं भविष्यति परन्तु एकं वाक्यं स्मरामि महतां कृपया यावत् भगवान् दययिष्यति। एकं वाक्यम् अतीव सुन्दरम् अस्माकं जीवने सर्वप्रकारेण उन्नतिकारकं वर्तते। महतां कृपया यावत् भगवान् कदा दययिष्यति भगवान् दयां कर्तुम् इच्छति परन्तु कदा दयां करिष्यति तत्र समाधानम् अपि वर्तते। महतां कृपया यावत् अस्माकम् उपरि वयं छात्राः अत्र एतादृशी अनुभूतिः भवति ब्रह्म सम्मेलनं तु अस्माभिः न दृष्टं परन्तु एते सर्वे छात्राः भारतीय संस्कृति रक्षण तत्पराः ते सर्वे अस्मिन् आधुनिक जीवने अपि तेषां सर्वं त्यागं कृत्वा संस्कृतिं प्रति तेषां जीवनम् अर्पयन्ति। भवतां कृते तु तत्र लाभः वर्तते परन्तु अस्माकम् अपि हृदये गद्गदितं भवति यद् भवन्तः अपि एतादृशे कलिकाले तत्र संस्कृतमाध्यमेन भवतां जीवनं यापयन्ति। अतः यदि जीवने सफलता अपेक्षिता चेत् अस्माकं यावन्तः गुरवः वर्तन्ते तेषां सर्वप्रकारेण एकेन प्रकारेण गुरवः कथयन्ति तेषाम् अनुसरणं कृतं भवति तथा एव अस्माकं जीवनं धन्यं भविष्यति। अन्यथा किमपि वदिष्यामः किमपि रटिष्यामः किमपि करिष्यामः परन्तु तत्र सफलता न भविष्यति। यावत् गुरु सन्तुष्ट न भवति तावत् छात्राणां कल्याणं न भवति। अस्माकमपि ममापि एतादृशं वर्तते मम तत्र समयस्य अभावः वर्तते गुरुजी बराबर तो पंडितः तत्र समयं न पालयन्ति तो ખાસ તો એટલા માટે ગુરુજીને આપણે વંદન કરીએ કે જેમને આટલું સરસ આટલું મોટું સંમેલનની અંદર આપણને સહકાર આપ્યો અને અમને પણ ગુરુજીના એટલા બધા આશીર્વાદ છે। મને ખાસ તો બહુ જ આશીર્વાદ છે મારા પરિવાર ઉપર તેમની કૃપાથી માતાજીની કૃપાથી આપણે એક નાના જીવજંતુમાંથી આપણે અત્યારે કંઈક બનવાનો પ્રયાસ કર્યો છે। તો એ ગુરુજી માટે આપણે શું આપણે કહી શકીએ પરંતુ ભગવાન એમને સતાયુ કરે સતાયુ સાથે દીર્ઘાયુ સાથે એમને સ્વાસ્થ્ય સારું આપે અને આવી ભારતીય સંસ્કૃતિની સેવા કરે એવી ભગવાનની માતા ચરણમાં પ્રાર્થના અને ગુરુજીના ચરણમાં પ્રાર્થના। એક મંત્ર આપણે શાસ્ત્રીજી કહે છે એક સાથે બધા બોલીશું કે જેથી એક માર્કંડેય મહાભાગ સર્વે જાણંતિ એવં શ્લોકમ બરાબર માર્કંડેય आयु आरोग्य ऐश्वर्य
कामावलेयासो हनुमाश्च विभीषण हनुमाश्च विभीषण परशुरामश्च परशुरामश्च सप्तैते चिरजीविनः सप्तैते चिरजीविनः। श्री कृष्ण जयंती।